येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम्। अथ माहेश्वराणि सूत्राणि अ इ उन् ऋलृक् ए ओं ऐ औच हयवरट् लण् ञमगणनं जभै घडदश जबगडदश ख फ छ ट त छटत कपै शशसर हल इति माहेश्वराणि सूत्राणि। अथ अष्टाध्यायी सूत्रपाठः। चतुर्थोऽध्यायः प्रथमः पादः। न्याप्रातिपदिकात् स्वौजसमौक्षष्टाभ्यां व्यस्ङेभ्यां व्यस्ङसिभ्यां व्यस्ङसोऽसाम्न्योः सुप् स्वौजसमौच्छष्टाभ्यां भ्यस्ङेभ्यां भ्यस्ङसिभ्यां भ्यस्ङसोऽसाम्न्योः सुप् स्वौजसमौच्छष्टाभ्यां भ्यस्ङेभ्यां भ्यस्ङसिभ्यां भ्यस्ङसोऽसाम्न्योः सुप् स्त्रियाम् अजाद्यतष्टाप् अजाद्यतष्टाप् ऋन्नेभ्यो ङीप् ऋन्नेभ्यो ङीप् उगितश्च वनोरच पादोन्यतरस्याम् ताबृचि तावृचि न षट्स्वस्रादिभ्यः मनः अनो बहुव्रीहेः डाबुभाभ्यामन्यतरस्याम् डाबुभाभ्यामन्यतरस्याम् अनुपसर्जनात् टिड्ढानै द्वयसद्दघ्नै मात्रच तयप्टक्ठैकैक्वरपः टिड्ढानं द्वयसज्जघ्नं मात्रच्तयप्ठक्ठन् कन्क्वरपः टिड्ढानं द्वयसज्जघ्नं मात्रच्तयप्ठक्ठन् कन्क्वरपः. See, this sutra we have to be very careful. It depends on where you break the sutra. Now the padacheda is given by the side on the screen. Suppose you say tiddhanai, so tiddhana na I cha cha ja ja nya, till if you tiddhanai, then dvaya sach, if you break like that. Otherwise dvaya saj, dagnach is there, but if it joins with makara anunasika sandhi, cha will become fifth letter, dagnai matrach. Now if you stop there, then you have to say matrach, matrach, then tayap. There is no anunasika there, therefore this matrach will remain as cha only. So tiddhanai dvaya sach dagnai matrach, if you tell continuously. Then you have tayap, thak, tai, thai, kai, kvarapaha. No issues there. Whatever is there in the sutra is there in the padacheda also. First half you have to be very careful. Where you stop, it depends on where we stop the sutra. Tiddhanai,
Tiddhanang, actually tiddhanai dvayasaj dagnai matrach tayap thak thai kai kwarapah. Yayascha ययश्च pracham shphatadhitah प्राचांस्फतद्धितः सर्वत्र लोहितादिकतान्तेभ्यः सर्वत्र लोहितादिकतान्तेभ्यः कौरव्यमाण्डूकाभ्यां च कौरव्यमाण्डूकाभ्यां च वयसि प्रथमे वयसि प्रथमे द्विगोः द्विगोः अपरिमाणभिस्ताचितकम्बल्येभ्यो न तद्धितलुकि अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितलुकि अपरिमाणविस्ताचितकम्बल्येभ्यो न तद्धितलुकि काण्डान्तात् क्षेत्रे पुरुषात् प्रमाणेन्यतरस्याम् बहुव्रीहेरूथसोङीष् संख्याव्ययादेर्नीप् दामहायनान्ताच्च अन उपधालोपिनोऽन्यतरस्याम् नित्यं संज्ञाच्छन्दसोः नित्यं संज्ञाच्छन्दसोः केवलमामकभागधेय पापापरसमानार्यकृतसुमङ्गलभेषजात् च केवलमामकभागधेय पापापरसमानार्यकृतसुमङ्गलभेषजाच्च केवलमामकभागधेय पापापरसमानार्यकृतसुमङ्गलभेषजाच्च रात्रेश्चाजसौ अन्तर्वत्पतिवतोर्नुक् पत्युर्नो यज्ञसंयोगे विभाषा स पूर्वस्य नित्यं सपत्न्यादिषु पूतक्रतोरै च वृषाकप्यग्निकुसितकुसीदानामुदात्तः मनोरौ वा वर्णादनुदात्तात्तोपधात्तो नः अन्यतोङीष षिद्गौरादिभ्यश्च Very good. So these are the three pratyas which are being discussed in the 4th chapter. Okay. Now
people who want to chant, please lift your hand. Tritiya Adhyaya onwards. Anybody can chant or read or whatever, but Tritiya Adhyaya onwards. First two Adhyayas, for the time being, we are parking for some time. Sumati Tarjani, okay. Tarjani Makwana. Namaste, sir. Namaste, sir. I would like to chant Tritiya Adhyaya Dvitiya Pada from 21 to 41. Okay. Arambam karotu. दिवा विभा निशा प्रभा भास्करान्तानन्तादि बहुनान्दी किं लिपि लिपि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्व हर्यतद्धनुररुषु कर्मणि भृतौ न शब्द तद्धन एक निमिषं तद्धनुररुषु अरुषु कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैरचाटु सूत्र मंत्र पदेषु स्तंभ शकृतोरिन् हरते धृतिनाथयोः पशौ फले ग्रहिरात्मं भरिश्च छन्दसि वनसन रक्षिमथाम् एजे खश नासिकास्तनयोर्ध्माधेटोः नाडी मुष्ट्योश्च उदिकूले रुजिवहोः वहाभ्रेल्यः परिमाणे पचः मितनखे च विद्वरुषोस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरं मदपाणिन्धमाश्च प्रियवशे वदः खच द्विषत्परयोस्तापेः वाचियमो व्रते पूः सर्वयोर्दारिसहोः। धन्यवादः सर। धन्यवादः। रामकृष्णन् श्रीनिवासन। श्रूयते महोदय? श्रूयते वा? नमस्ते महोदय। नमस्ते, राम राम। अथ तृतीयोऽध्यायः प्रथमपादः 1 to 20। ओके। अथ तृतीयोऽध्यायः प्रथमपादः प्रत्ययः परस्याम् आद्युदात्तश्च अनुदात्तौ सुप्पिदौ गुप्तिकिद्भ्यः मान् वदधान् शान्भ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समानकर्तृकाधिष्ठायां वा सुप आत्मनः क्यच् काम्यश्च उपमानादाचारे कर्तृक्यं सलोपश्च वृषादिभ्यो बुष्यश्चेर्लोपश्च हलः लोहितादिडाभ्यश्च कष्टाय क्रमणे। एक निमिषं। वृषादिभ्यो भुव्यच्वेर्लोपश्च हलः भुव्यच्वेर्लोपश्च हलः भुव्यच्वेर्लोप वृषादिभ्यो भुव्यश्चेर्लोपश्च हलः लोहिताहि डाभ्यः कष्टाय क्रमणे कर्मणो रोमन्ततपोभ्यां वर्तिचरोः वाष्पोष्मभ्यामुद्वमने शब्दचैरकलाहाभ्रकण्ड मेघेभ्यः कर्णे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रङ्क्यश् पुच्छभाण्डचीवराणिं। धन्यवादः। नमस्ते। नमस्ते महोदय। राव महोदय। नमस्करोमि। दृष्ट्वा एव वदामि भोः। अस्तु। प्रत्ययः परश्च आजुदात्तश्च अनुदत्तौ सुपितौ गुप्तिकिभ्यः सन् मान् बहधांस्म्याभ्यो दीर्घश्चाभ्यासश्च धातोः कर्मणः समानुकर्तृकादिच्छायां वा सुप आत्मनः क्यच काम्यश्च उपमानादाचारे कर्तृक्यं सलोपश्च वृषादिभ्यो भुव्यच्वेर्लोपश्च अलः लोहितादिडाढ्यक्यश
कष्टाय क्रमणे कर्मणः रोमन्ततपोभ्यां वर्तिचिरोः बाष्पोष्माभ्याम् उद्गमने शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रज्ञ च उच्चभाण्डचीवराण्डिङ् मुण्डमिश्रलक्षण लवणवतवस्त्र अलकलकृत तुस्तेभ्यो निचु तावदेव महोदय। अस्तु, धन्यवादाः। अमित महोदय। राम राम महोदय। तृतीय अध्याये प्रथम पादः प्रारंभात् प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ। महोदय स्क्रीन गुप्तिस्किभ्यस्सन् मानबधदान सांभ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समान कर्तिकादिच्छायां वा सुप आत्मनक्यच काम्यच्च उपमानादाचारे कर्तुक्यं सलोपश्च भृसादिभ्यो भुव्यत्वेरलोपश्च हलः लोहितादिडाद्यक्य कष्टाय क्रमणे कर्मणः रोमन्थतपोभ्यां वर्तिचरोः शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्तन्यक्यच पुच्छभाण्डचीवराण्यं मुण्डमिश्रलक्षणलवणव्रतवस्त्रहलकलकृतस्तुभ्यो निज धातोरेकाचो हलादिक्रि कृततुस्तेभ्यो धातेरेकाचो हलादिक्रिया समविहारेयं नित्यं कौटिल्ये गतौ लुप सद चर जप जब दह दस ग्रीभ्यो भावगर्हायाम्। अस्तु, धन्यवादाः। वेंकटेश्वरन गोपाल। नमस्कारं सर। प्रथम पाद तृतीय अध्याये 41 to 61 विदां कुर्वन्त्वित्यन्यतरस्याम् अभ्युत्सादयां प्रजनयां चिकयां रमयां मकः पावयां क्रियात् विदा मक्रन्निति छन्दसि श्री लुङि श्ले सिच शल युगुपदा दनिटः सह श्लिषि आलिङ्गने न दृशः निश्री दृसृभ्यः कर्तरिचं विभाषा धेष्व्योः गुपे छन्दसि नोन यति ध्वन यत्यर्धयतिभ्यः अस्यति व्यक्तिख्यातिभ्योऽङ् लिपि सिचिह्वश्च आत्मनेपदेष्वन्यतरस्याम् उषादिद्युताद्धितः परस्मैपदेषु सर्ति शास्त्रयतिभ्यश्च हरितो वा स्तम्भु मृचु म्लिचु ग्लुचु ग्लुचु ग्लु ग्लुञ्चुष्भिभ्यश्च कृमृ द्रुहि हिभ्यच्छन्दसि चिञ्चे पदः दीपजन बुध पूरिता इप्यो इन्यतरस्याम् अच कर्मकर्तरि द्रुहश्च न रुदः तपो नुदापे च चिन् भावकर्मणोः सार्वधातुके यक् कर्तरिषप् दिवादिभ्यश्चन वा ब्राश
वाभ्राशब्लाशभ्रमुक्रमुक्लमुत्रसि त्रुटि लशः यशोनुपसर्गात् संयसश्च स्वादिभ्यश्नुः श्रुवश्रुच अक्षोन्यतरस्यां तनूकरणे तक्षः तुतादिभ्यशः रुदादिभ्यश्नं तनादिकृज्भ्यूः दिन्विकृण्व्योच्च क्रियादिभ्यश्नाः तावदेव। धन्यवादः। सुमति भगिनी। नमस्ते महोदय, श्रूयते? विंशतिसूत्राणि एव महोदय ह्यः यत्र त्यक्तवती 81तमं सूत्रम् आरभ्य। अस्तु, आरम्भं करोतु। 3.281 बहुलमाभीक्ष्णे। अस्तु। बहुलमाभीक्ष्णे मनः आत्ममानेखश्च भूतेः करणे यजः कर्मणि हनः। भूतेः इति नास्ति, भूते। ओके, मया तु विसर्गः स्थापितम्। भूते न मया लिखितं। ओके, भूते करणे यजः कर्मणि हनः ब्रह्म भ्रूणवृत्रेषु क्विप् बहुलं छन्दसि सुकर्म पाप मंत्र पुण्येषु प्रियः सोमे सुयः अग्नौ चे कर्मण्यज्ञाख्यायां कर्मणि विक्रियः दृशे क्वणिप् राजनियुधि क्रियः सहे च सप्तम्यां जनेटः पंचम्याम जातौ उपसर्गे च संज्ञायाम् अनौ कर्मणि अन्येष्वपि दृश्यते। एतावदेव महोदय। धन्यवादः। धन्यवाद महोदय। Just before I close the class, I just want to tell one few sentences for the feedback from the judge on the test. The test results will be uploaded soon in the website, and you will get a mail. You can see the results, etc. The most important feedback that judges told was the pronunciation. The pronunciation of barring a few, out of 64 people who took the test, I think pronunciation was good only for about 10 people, 10 to 12 people. That is what approximately she said. So the point was, most of you are very, very careless in your pronunciation. Anyhow, it is daily class. Anyhow, I am going to recite in front of Venkat, who is this one who is hearing to me. You don't bother to correct the pronunciation even after telling many times. So I have also become tuned to your style. I don't correct certain people's pronunciation itself because you don't correct yourself. I am just seriously telling this, and this will be evident when you see the marks of your exam. For example, most of the elders, barring a few, most of the elders who they don't pronounce the Mahaprana at all. They don't take that effort. Rajani Yudhi Kriyaha. They don't take the effort to pronounce the Mahaprana correctly at all. Hrasva Dirgha is okay, but Mahaprana, the effort that is required to pronounce the Mahaprana letters are not at all there. Agnau, Che, the Visarga, the how you start and how you end, it should look like it is a very flow. It's a flow of a mantra from your mouth. That is how the sutra recitation should look like. Sutra chanting should look like. It looks like as though you are reading some newspaper article in Sanskrit. Most of you, when you are telling, I don't want to name anybody, but I am most of you when you read, and even when I correct many times, you don't correct yourself. So it is good that the judge has also given the same feedback. Now at least you should attempt to correct it. If you don't attempt to correct it, that will become a practice.
So let me see if from Monday, if all of you can correct yourself. And there is no hurry in reciting 40 sutras. You need not recite 40 sutras. You can recite 10 sutras. But recite 10 sutras properly, correctly, and with Alpa Prana, Mahaprana, with the correct pronunciation. That is the request which I have with all of you. If my words are harsh, please forgive me. But all of you have to improve in your pronunciation of these sutras. Pronunciation is very, very poor. That is a feedback from the judge also. Yenakshara samamnayam adhigamya maheshwarat kritsnam vyakaranam proktan tasmai panina ye namaha. Dhanyavadaha. Ram Ram Ram.